ॐ कर्पूरगौरं करुणावतारं संसारसारं बुद्गेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि। ॐ कर्पूरगौरं करुणावतारं संसारसारं बुद्गेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि। ॐ कर्पूरगौरं करुणावतारं संसारसारं बुद्गेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि। ॐ कर्पूरगौरं करुणावतारं संसारसारं बुद्गेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि। ॐ कर्पूरगौरं करुणावतारं संसारसारं बुद्गेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि। ॐ कर्पूरगौरं करुणावतारं संसारसारं बुद्गेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि। ॐ कर्पूरगौरं करुणावतारं संसारसारं बुद्गेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि। ॐ कर्पूरगौरं करुणावतारं संसारसारं बुद्गेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि। ॐ कर्पूरगौरं करुणावतारं संसारसारं बुद्गेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि। ॐ कर्पूरगौरं करुणावतारं संसारसारं बुद्गेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि। ॐ कर्पूरगौरं करुणावतारं संसारसारं बुद्गेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि। ॐ कर्पूरगौरं करुणावतारं संसारसारं बुद्गेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि। ॐ कर्पूरगौरं करुणावतारं संसारसारं बुद्गेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि। ॐ कर्पूरगौरं करुणावतारं संसारसारं बुद्गेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि। ॐ कर्पूरगौरं करुणावतारं संसारसारं बुद्गेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि। ॐ कर्पूरगौरं करुणावतारं संसारसारं बुद्गेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि। ॐ कर्पूरगौरं करुणावतारं संसारसारं बुद्गेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि। ॐ कर्पूरगौरं करुणावतारं संसारसारं बुद्गेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि। ॐ कर्पूरगौरं करुणावतारं संसारसारं बुद्गेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि। ॐ कर्पूरगौरं करुणावतारं संसारसारं बुद्गेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि। ॐ कर्पूरगौरं करुणावतारं संसारसारं बुद्गेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि। ॐ कर्पूरगौरं करुणावतारं संसारसारं बुद्गेन्द्रहारं सदा वसन्तं हृदयारविन्दे
भवं भवानी सहितं नमामि। ॐ कर्पूरगौरं करुणावतारं संसारसारं बुद्गेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि। ॐ कर्पूरगौरं करुणावतारं संसारसारं बुद्गेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि। ॐ कर्पूरगौरं करुणावतारं संसारसारं बुद्गेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि। ॐ कर्पूरगौरं करुणावतारं संसारसारं बुद्गेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि। ॐ कर्पूरगौरं करुणावतारं संसारसारं बुद्गेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि। ॐ कर्पूरगौरं करुणावतारं संसारसारं बुद्गेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि। ॐ कर्पूरगौरं करुणावतारं संसारसारं बुद्गेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि। ॐ कर्पूरगौरं करुणावतारं संसारसारं बुद्गेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि। ॐ कर्पूरगौरं करुणावतारं संसारसारं बुद्गेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि। ॐ कर्पूरगौरं करुणावतारं संसारसारं बुद्गेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि। ॐ कर्पूरगौरं करुणावतारं संसारसारं बुद्गेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि। ॐ कर्पूरगौरं करुणावतारं संसारसारं बुद्गेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि। ॐ कर्पूरगौरं करुणावतारं संसारसारं बुद्गेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि। ॐ कर्पूरगौरं करुणावतारं संसारसारं बुद्गेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि। ॐ कर्पूरगौरं करुणावतारं संसारसारं बुद्गेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि। ॐ कर्पूरगौरं करुणावतारं संसारसारं बुद्गेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि। ॐ कर्पूरगौरं करुणावतारं संसारसारं बुद्गेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि। ॐ कर्पूरगौरं करुणावतारं संसारसारं बुद्गेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि। ॐ कर्पूरगौरं करुणावतारं संसारसारं बुद्गेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि। ॐ कर्पूरगौरं करुणावतारं संसारसारं बुद्गेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि। ॐ कर्पूरगौरं करुणावतारं संसारसारं बुद्गेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि। ॐ कर्पूरगौरं करुणावतारं संसारसारं बुद्गेन्द्रहारं सदा वसन्तं हृदयारविन्दे
भवं भवानी सहितं नमामि। ॐ कर्पूरगौरं करुणावतारं संसारसारं बुद्धिगेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि। ॐ कर्पूरगौरं करुणावतारं संसारसारं बुद्धिगेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि।